सिद्धेश्वराष्टकम्। महातीर्थराजस्य तीरे विभान्तं महाभूतिरूपं महात्मैकवेद्यं महासिद्धिपूगप्रदानैकदक्षं भजात्रैव सिद्धेश्वरं चित्तशम्भुं। मनोजस्त्वदक्षग्निभस्मावशेषो मदानच्यदक्षो गतः शोच्यभावं मनोजाच्छदक्षान्नितान्तं मदान्रो व्रजे निर्मदत्वाय सिद्धेश्वरं तम्। इयं चापि गङ्गा निभद्रा कपर्जे मदाढ्यायतः सा कनक्षीरकल्पं विसृष्टा जगत्पापनाशयेन स्वयं चित्तसिद्धेश्वरं चिन्तयैनं। न तेऽन्तो न चादिर्हरिः सोऽपि दाता वराही भवन्यूर्ध्वहंसी भवञ्च ददातेऽत्र साक्ष्यं भजे भान्तमेव महालिङ्गरूपेण सिद्धेश्वरं तम्। शिवोऽयं प्रदेशो महान् मध्यदेशः शिवा जाह्नवी नित्यसिद्धप्रवाहा। शिवस्त्वं शिवं नित्यसिद्धं ददानः शिवो नः सदा देव सिद्धेश्वरस्याः। पदाब्जे त्वदीये स्वकीयाक्षिपद्मं पुराभूषणत्वेन नारायणोदात्। इतीदं पुरावृतमध्यात्र सत्यं बदर्यो हरिः साधु सिद्धेश्वरादात्। कपार्दात् त्वदीयाद् विसृष्टापि गङ्गा पुनः सेवितुं त्वामहो बद्धवाञ्छा। सकाशे त्वदीयेतिभारप्रवाहा निजाम्रोऽभिषेकाय सिद्धेश्वरागात्। न मत्तोऽस्म्यहं चेन्न मत्तोऽसि भिन्नो न मत्तोषितस्त्वं न मत्तोष दाता न मत्तोऽसि भिन्नस्त्वमित्यैक्यतोषं न मद्रुः प्रदेहीह सिद्धेश्वरत्वम्। इति प्रयोगसिद्धेशभक्तिभृज्ञानता हृदि श्लोकाष्टकमिदं पुण्यं नित्यं वर्धयतां शुभम्। प्रातःस्मरण श्लोक। कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले तु गौरी स्यात् प्रभाते करदर्शनम्। समुद्रवसने देवी पर्वतस्तनमण्डिते विष्णुपत्नि नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। सन्ध्यायाम् अर्घ्य।